दे रहा हूँ। आने वाली 9 अगस्त दिन शनिवार देवादिदेव श्रेयांशनाथ भगवान का मोक्ष कल्याणक, साथ ही साथ श्रमण संस्कृति रक्षा दिवस यानी रक्षाबंधन का पर्व, इसे महामहोत्सव के रूप में मनाएंगे। भगवान श्रेयांशनाथ का मोक्ष कल्याण निर्वाण लाडू के माध्यम से और महापूजा और महाभिषेक के माध्यम से करेंगे। साथ ही साथ श्रमण संस्कृति रक्षा दिवस रक्षाबंधन का दिन बड़े उत्साह और आनंद के साथ हम मनाएंगे कि हमारे उन 700 मुनिराजों का उपसर्ग दूर हुआ था उसी ही दिन। तो आइए इस दिन हम करेंगे इन 700 मुनिराजों की पूजन, साथ ही साथ विष्णु कुमार मुनिराज सहित 701 मुनिराजों की पूजन करेंगे और महाअर्घ समर्पण करेंगे। प्रत्येक मुनिराज के लिए एक एक अर्घ श्रीफल के साथ भेंट करेंगे। तो जिन्हें भी ये सौभाग्य लेना हो 700 श्रीफल भेंट करने का, अर्घ के माध्यम से चढ़ाने का, वो स्वयं आकर के करे। नहीं आ पा रहे तो ऑनलाइन के माध्यम से भी यह सौभाग्य आप कर सकते हैं। 24,000 रुपये की राशि के माध्यम से आप 700 श्रीफल चढ़ा सकते हैं और अपने जीवन को मंगलमय बना सकते हैं और अपने उन मुनिराजों को जिनका उपसर्ग दूर हुआ था उनके लिए मंगल भावना कर सकते हैं। जिन्हें 700 श्रीफल चढ़ाने की गुंजाइश नहीं है तो वह 100 श्रीफल चढ़ा सकता है 3500 रुपये की राशि के माध्यम से। तो जिन्हें जो भी करना हो, 7 अगस्त दिन शनिवार श्रवण संस्कृति रक्षा दिवस आप सब के लिए सौगात लेके आ रहा है कि हम भगवान के उन चरणों को नमस्कार करें श्रेयांशनाथ के, जिनका कि मोक्ष कल्याणक है। साथ ही साथ भगवान के चरणों में बैठ करके उन 700 मुनिराजों को स्वर्ग दूर हुआ था उसकी खुशी मनाते हुए रक्षाबंधन का पर्व मनाएंगे। आपका सौभाग्य बुला रहा है, ज्ञानोदय पधारें और अपने पुण्य का वर्धन करें, पापों का प्रक्षालन करें और जीवन को मंगलमय बनाएं। नाथ भगवान की जय, लो श्रीमतीनाथ भगवान की जय, भगवान की गर्भ कल्याणक दिवस की जय। श्रीमन्नितामर शिरस्तट रत्न दीप्ति तोया वैभासी चरणा पूजयोग्मीशम अर्हन्ते मुन्नते पदे पदे माभिनमे तन्मूर्ति शोधदभिषेक विधिं करेसि। अथ पौराणिक देवंदनायां पूर्वाचार्य कमण सकर्चार्थम भाव पूजा बंद स्तव समेतम श्री पंच महागुरुभक्ति वत्सर कायोत्सर्गम कुर्वेहम। बैठ जाए। करा प्रतिमा जिनस्य संस्नापयन्ति पुरहूत मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योग तत्व मुज्जल दिया कुसुमं छिपामि दिव्य पुष्पांजलि छिपामि। श्रीकार बनाए प्रदीप जी, श्रीकार बनाओ। श्री ठिक्लप्ते विशदाक्षतोदयी श्री प्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चंद्रमसीति वार्तां सत्यापयन्ति श्रियां लिखामि। ओम ह्रीं अरं श्रीकारलेखनं करोमि। पांडुकशिला को स्पर्श करें। कनकाध्रीनिभं कम्रं पावनं पूर्णकारणं स्थापयामि परम पीठं जनस्नाये भक्तिता। ओम ह्रीं श्री परम पीठ स्थापनं करोमि। चामर सुदर्पण पीठ कोम तालध्वजा तप निवारक भूषिताग्रे वर्धस्य नंदे जय पाठे पदाभिलेभि सिंहासने जिन भवन्ते महं श्रयामि। विश्वाधिसुभिरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धर्तनाथ भगवान पांडुकशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु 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 भगवते। कृष्णे परिवर्य विधौ सुरेन्द्र क्षीराब्धिवारि भिरपुरयदुग्धकुम्भं तास्यां दृशानिव विभावयथार्णीयान् संस्थापये कुसुमचन्दन भूषिताग्रान् शातकुम्भ्य कौम्बोधान् क्षीराब्धिस्तुय पूरितान्। स्थापयामि जिनस्नाने चंदनादि सुचर्चितान् ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लें वहाँ से अर्घ लें सब लोग खड़े जो। आनंद निरे भरेश्वरे परमादिगानै वादित्र पुरे जयेश कला प्रशस्तै उद्गीयमाने जगति पति कीर्ति मेनाम पीठस्थलीं वसुविधार चरयोल्लसामि। ओम ह्रीं पीठिताय जनाय अर्घम निरपामति स्वाहा। श्रीमान प्रदीरपिहीन तप्त गत्वापि भक्ति वशदा परमादिदेव तमसीय कल्मष गणोन्मथनाय देवे शुद्धोदके रविनयामि महाभिषेकम्। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तैलचिति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वान् सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान् जलिन स्नापमिति स्वाहा। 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 सकल भुवननाथम तव जिनेन्द्रम सुरेन्द्रै रविशमाप्तम स्नातकम स्नापय यद्विश्वारामिद्वा प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान् जलिन स्नापमिति स्वाहा। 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 सुंदर शरीर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। पूरा खाली करो, दूसरा उठाओ। ओम ह्रीं अरम सुगंधित बपु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम स्वेद रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम मलमूत्र रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम हितमित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम अतुलबल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम श्वेत रक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम समचतुर्थ संस्थान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम वज्रशम नारसहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम सुविक्षिता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम आकाश गमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन शुभमते स्वाहा। ओम ह्रीं अरम कमलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम नक्केश वृद्धि रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम अपलक दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम छाया रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम सर्वभाषा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम मैत्री भाव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम दिशा निर्मलता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। शुभमते स्वाहा। ओम ह्रीं अरम निर्मल आकाश विशेषण युक्त श्री मुनिश्वतनाथ। मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम सर्व ऋतु फलित विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम निर्मल भूमि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम स्वर्ण कमल विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम सुगंधित पवन विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम जय ध्वनि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम गंधोदक वृष्टि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम कंटक भूरहित विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पंचास्तर विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अशोक वृक्ष विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम छत्रत्रय विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दुंदुभि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अवधि ज्ञान बुद्धिरिद्धिक श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मन प्रज्ञान बुद्धिरिद्धिक श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं केवल ज्ञान बुद्धिरिद्धिक श्री मनीश्वतनाथ जिनेन्द्राय नमः। जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम कोष्ठ बुद्धिरिद्धिक श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पदानुषाण्य बुद्धिरिद्धिक श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम सभिन्न स्रोतत्व बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर स्वादित्य बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर स्पर्शत्व बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर घ्राणत्व बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धिरिद्युक्त भ्रमणत्व बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दश पूर्वित्व बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम चतुर्दश पूर्वित्व बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्रज्ञा समर्थ बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्रत्येक बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम बाधित्य बुद्धिरिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अणिमा विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं महिमा विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं लघ्मा विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं गरिमा विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्राप्ति विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पराक्रम विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम ईसत्व विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम भाषित विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अप्रतिघात विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अंतर्ध्यान विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम कामरूप विक्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम नवस्थलगामी चाणिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम जलचारण क्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम जंघाचारण क्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम फल पुष्पत्र चारण क्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अग्निधूम चारण क्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम मेघधारा चारण क्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम तंतु चारण क्रियारिद्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम। ओम ह्रीं मरम ज्योतिष चारण क्रिया श्री मुनिश्वेताथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम मरुच्चारण क्रिया श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम उग्र तप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम दीप्त तप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम तप्त तप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम महातप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम घोर तप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम घोर पराक्रम तप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तप श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम मनवचन काय त्रियोग बल श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम अमर्ष औषधि श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम छल औषधि श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम जल औषधि श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम मल्ल औषधि श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम विप्रस औषधि श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम सर्व औषधि श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम मुख निर्विसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम दृष्टि निर्विसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। अंतिम 8 कलश आशिविसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम दृष्टि विसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम क्षीर स्राविसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम मधुस्राविसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम अमृतस्राविसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम सर्पी स्राविसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम अक्षीण महानसृद्य श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। ओम ह्रीं मरम अक्षीण महालय रिद्धि युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। स्वांति स्वाहा। मुको श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचे पाचे। ओम नमो अर्हं झं झीं छीं हं शा जं भों रा या शा छां छीं छूं छे छै छों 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 छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौ ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमो हृति भगवते श्रीमते ठाट। अस्माकं भारतवर्ष में जितने आचार्य मुनि आर्का छुल्लक छुल्लिका संगे समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वमार्थम श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान प्रदीप जी, श्रीमती विमलेश जी, श्रीमान विश्वदीप जी, श्रीमती डार्मिन जी, श्रीमान अदीप जी, श्रीमती दिव्या जी, नब्बे जी, आलिया जी, अर्जोई जी, नोएडा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी गजेंद्र जी, माया देवी जी, गौतम जी, गिरीश जी, गौरव जी, गिन्नी गुरु परिवार इंदौर की शुभकामना। श्रेष्ठी चौधरी अशोक कुमार जी, श्रीमती मीना जी, नैवेद जी, डॉक्टर निधि जी, डॉक्टर नितिन जी, नवधा जी, लखनऊ परिवार शुभकामना। श्रेष्ठी ज्ञानचंद जी, विजया देवी जी, अजित जी, रंजीता जी, निष्का जी, धर्मचंद जी, अजय जी, गुंजन जी, दिव्यांग जी, क्यारा जी, नलवाड़ी गुवाहाटी के लिए शुभकामना। श्रेष्ठ सुशील जी, श्रीमती संगीता जी, पुलकित जी, हर्षिता जी, गुवाहाटी परिवार के लिए बहुत बहुत मंगल शुभकामना। श्रेष्ठ अर्णव जैन पढ़ाई में सफलता के लिए बहुत बहुत अर्णव के लिए मंगलमय शुभकामना। समस्त प्रकार की विघ्न बाधा अर्णव के लिए बहुत बहुत शुभकामना। विक्रम जी, निधि जी, राजन जी, मीरा जी, बीरन जी, समस्त बेंगलोर परिवार शुभकामना। श्रेष्ठ श्रीमती पूजा जी, तेजा जी, कन्हेड़ श्रीमती अल्पना जी, सारंग जी, वान जी, ईशान जी, समस्त कान्हड़ परिवार पुणे निवासना डॉक्टर श्रीमती अर्चना जी, मनोज जी, तन्मय जी, सृष्टि जी, समस्त रणबे परिवार कोणेली पुषद महाराष्ट्र के लिए बहुत बहुत शुभकामना। श्रेष्ठी महावीर जी, सुकुमाल जी, राजेश जी, त्रिलोकचंद जी, रमेश चंद जी जैन, सुख शांति व्यापार वृद्धि के लिए मंगलमय शुभकामना। परबिया परिवार उज्जैन के लिए बहुत बहुत मंगलमय। महावीर जी, सुकुमाल जी, राजेश जी, त्रिलोकचंद, रमेश चंद जी के बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी आनंद कुमार जैन, श्रीमती उषा जैन, अंकित जैन, श्रीमती लाची जैन, वेदांशी जैन, ललितपुर परिवार के लिए शुभकामना। श्रेष्ठी दिनेश जी, श्रीमती मीना जी, सुमित जी, सुरभि जी, मेहान जी, अंकित जी, नुपुर जी, मोहित जी जैन, सिल्लोड़ महाराष्ट्र के लिए मंगलमय शुभकामना। श्रेष्ठी सुशील जी, श्रीमती अनीता जी, नितेश जी, नुपुर जी, तन्मय जी, बिहान जी, नोएडा परिवार शुभकामना। श्रेष्ठी प्रवीण जी, चारू जी, निश्चय जी, रति जी, निष्प्र जी, द्रव्य जी, नोएडा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी प्रदीप जी, बिमलेश जी, विश्वदीप जी, डारमिन जी, अमरदीप जी, दिव्या जी, नव्य जी, आलिया जी, अर्जुई, नोएडा परिवार में शुभकामना। श्रेष्ठी सौरभ जैन आरोग्यार्थम शीघ्र स्वादा सौरभ जबलपुर मंगलमय शुभकामना। भरत जैन छपारा आरोग्यार्थम पल्लवी जी जैन अजमेर आरोग्यार्थम शीघ्र स्वादा मुकेश जी, रचना जी, सिद्धांत जी, मेघा जी, सारान जी, प्रतापगढ़ निवासना राजस्थान पूरे परिवार की शुभकामना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य पर स्वर्ग प्रसंतुना। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशति अरंतो भगवंता सर्वज्ञ परमंगल नाम दिया समस्त शांति परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्नतिरूपाय दिव्य तेजमूर्ताय प्रभा मंडल मंडिताय द्वादश गण सहिताय चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहताय षट चत्वारि गुण सहिताय परमेष्टि परम प्रयुक्ताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक महि व्याप्त अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन सुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय सर्वधर्मणय धृत मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर्संगोपसर्ग विनाशनाय घाती कर्म शंकराय अजरा अस्माकम श्रावक श्रेष्ठ श्रीमान प्रदीप जी, श्रीमती बिमलेश जी, विश्वदीप जी, श्रीमती डारमिन जी, अमरदीप जी, श्रीमती दिव्या जी, नव्य जी, आलिया जी, अर्जुन जी, नोएडा परिवार के लिए बहुत बहुत मंगल। श्रीमान गजेंद्र जी, मायादेवी जी, गौतम जी, गिरीश जी, गौरव जी, समस्त गिन्नी ग्रुप परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठ चौधरी अशोक जी, श्रीमती मीना जी, डॉक्टर निधि नैवेद जी, नवधा जी, समस्त परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमान ज्ञानचंद जी, विजया देवी जी, अजित जी, रंजीत जी, निष्का जी, नलवाड़ी धर्मचंद जी, अजय जी, गुंजन जी, दिव्यांग जी, क्यारा जी, नलवाड़ी गुवाहाटी परिवार शुभकामना। सुशील जी, श्रीमती संगीता जी, पुलकित जी, हर्षिता जी, गुवाहाटी परिवार के लिए शुभकामना। श्रेष्ठ अर्णव जी, पढ़ाई में सफलता, समस्त प्रकार की विघ्न बाधन और अर्णव के लिए बहुत बहुत शुभकामना। विक्रम जी जैन, स्वास्थ्य मंगलमय शुभकामना। निधि जी, राजन जी, बीरेन जी, मीरा जी, बेंगलोर पर श्रीमती पूजा जी, तेजा जी, कन्हेड़, श्रीमती अल्पना जी, सारंग जी, इवान जी, ईशान जी, समस्त कन्हेड़ परिवार पुणे के लिए शुभकामना। डॉक्टर श्रीमती अर्चना जी, मनोज जी, तन्मय जी, सृष्टि जी, समस्त रणबे परिवार कोढ़ी पुषद महाराष्ट्र के लिए शुभकामना। महावीर प्रसाद जी, सुकुमाल जी, राजेश जी, त्रिलोकचंद जी, रमेश चंद जी जैन, सुख शांति व्यापार वृद्धि मंगलमय परिवार जैन के लिए शुभकामना। आनंद कुमार जी, श्रीमती उषा जी, अंकित जी, श्रीमती लाची जी, वेदांशी जी, ललितपुर परिवार के लिए शुभकामना। श्रेष्ठ दिनेश जी, श्रीमती मीना जी, सुमित जी, सुरभि जी, मेहान जी, अंकित जी, नुपुर जी, मोहित जी, सिल्लौड़ परिवार महाराष्ट्र के लिए शुभकामना। सुशील कुमार जी, श्रीमती अनीता जी, नितेश जी, नुपुर जी, तन्मय जी, बिहान जी, नोएडा परिवार शुभकामना। श्रेष्ठ प्रवीण जी, चारू जी, निश्चय जी, रति जी, निष्प्र जी, द्रव्य जी, नोएडा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। सौरभ जैन जबलपुर आरोग्यार्थम शीघ्र स्वास्थ्यम समस्त प्रकार की विघ्न बाधा निवार्थम भरत जैन आरोग्यार्थम पल्लवी जैन आरोग्यार्थम मुकेश जी, रचना सिद्धांत जी, मेघा जी, सारान जी, प्रतापगढ़ के लिए शुभकामना। समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता परिवार मंगलमय शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो श्रीजन विश्वस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षीणा सिद्धोष्कमशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रणाशनाय सर्वोपत्ति विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांति कराय। ओम ह्रां ह्रीं ह्रूं भ्रभुरास्य औसनमा मम सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं बलि कामं क्रोधं पापं वैरं च अग्नि वायुभयं सर्वशत्रु विघ्नं सर्वोपसर्गं सर्वविघ्नं राजभयं सर्वचोर दुष्टभयं सर्वसिक सिंहादिभयं ग्रहभयं सर्वदोष व्याधिं डामरं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कनरोगं फंगस रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च नरमारिं सर्वजस्सुगो महिष्मारिं सर्वासिधानि तथा पत्र पुष्प फलमारिं सर्वाष्टमारिं सर्वक्रूर वैताल साकनी डाकनी भयानि सर्ववेदनीयं सर्वमोहनीयं। सर्वास्मारें अस्माकं श्रावक श्रेष्ठ श्रीमान प्रदीप जी, श्रीमती बिमलेश जी, विश्वदीप जी, श्रीमती डार्मी जी, अमरदीप जी, श्रीमती दिव्या जी, नव्य जी, आलिया जी, अर्जोई जी, नोएडा परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ गजेंद्र जी, श्रीमती मायादेवी जी, गौतम जी, गिरीश जी, गौरव जी, गिन्नी ग्रुप परिवार इंदौर के लिए शुभकामना। चौधरी अशोक कुमार जी, श्रीमती मीना जी, डॉक्टर नितिन जी, नैवेद जी, नवधा जी, लखनऊ परिवार के लिए शुभकामना। ज्ञानचंद जी, विजया देवी जी, अंजलि जी, रंजीता जी, निष्का जी, धर्मचंद जी, अजय जी, गुंजन जी, दिव्यांग जी, क्यारा जी, नलवाड़ी गुवाहाटी वाले शुभकामना। श्रेष्ठ सुशील जी, श्रीमती शंकिता जी, पुलकित जी, हर्षिता जी, गुवाहाटी परिवार के लिए बहुत बहुत मंगलमय शुभकामना। अर्णव जैन पढ़ाई में सफलता के लिए मंगलमय, समस्त प्रकार की विघ्न बाधा अर्णव के लिए बहुत बहुत शुभकामना। विक्रम जी समस्त प्रकार की विघ्न बाधा निवारण। निधि जी, राजन जी, बीरन जी, मीरा जी, बेंगलुरु परिवार शुभकामना। श्रीमती पूजा जी, तेजा जी, श्रीमती अल्पना जी, सारंग जी, वान जी, ईशान जी, समस्त कान्हेड़ परिवार पुणे के लिए शुभकामना। डॉक्टर श्रीमती अर्चना जी, मनोज जी, तन्मय जी, सृष्टि जी, समस्त रणवीर परिवार कोणेंदी पुरुषोत्त के लिए शुभकामना। महावीर जी जैन, सुखमाल जी, राजेश जी, त्रिलोकचंद जी, रमेश चंद जी जैन, सुख शांति व्यापार वृद्धि पूरबी परिवार जैन के लिए शुभकामना। आनंद जी, श्रीमती उषा जी, अंकित जी, श्रीमती लाची जी, वेदांशी जी, ललितपुर परिवार शुभकामना। दिनेश जी, श्रीमती मीना जी, सुमित जी, सुरभि जी, मेहान जी, अंकित जी, नुपुर जी, मोहित जी, मोहित जी, सिल्लोड़ महाराष्ट्र शुभकामना। सुशील जी, श्रीमती अनीता जी, नितेश जी, नुपुर जी, तन्मय जी, बिहान जी, नोएडा परिवार शुभकामना। श्रेष्ठ प्रवीण जी, चारू जी, निश्चय जी, रति जी, निष्प्र जी, द्रव्य जी, नोएडा परिवार की शुभकामना। समस्त तीर्थरक्षक गौरक्षक समस्त विधान जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना। किसी परिवार को रोगी या दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य की शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से देखते हैं समस्त परिवार के लिए मंगलमय शुभकामना। अशुभ करजन दुखानी, अशुभ करजन दुखानी, अशुभ करजन दुखानी, दुष्ट जन कृतान मंत्र तंत्र दृष्टि मिष्टि छल क्षुद्र दोषान सर्व दुष्ट देव दानव वीर नन्हा सिंह निकृत दोषान सर्व नागजनित विषयानि पर स्थावर जंगम रसिक सर्पादिक दोषान श्रीहर्षपति के दोषान पर शत्रुमाटन विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं असभ्य दिगंबर जन ज्ञानोदिति छितनाली लस्य परिशुद्धार्थम जगत परिशुद्धार्थम समस्त निर्वाण कानन सनन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौरवी शांति पूरा पूरा सर जीवानंद सर्जनानंद सर्वभ्यानंद सर गोकुलानंद सर राजानंद सर ग्राम नगर खेट करवट मट्टा पत्तानुवर संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्यम छरोगे सस्रस्तु विदयते श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं समस्त शांतिहारा परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अर्थना विद्येन वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। माहिरवल्ली विलासं सकल सुखफलिदल्पं धीरं वीरं सर्वस्कृतकीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतिं दुच्छै प्रतापं कान्तिं शांति समाधि विस्तृता जित्वाम् उत्तमां शांतिधारा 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 संपूजकानां प्रतिपालकनितीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र वरो श्री शांतिनाथ श्री मनुष्यनाथ भगवान की जय।